हरिप्रिया स्तोत्रम् त्रिलोकजननीं देवीं सुरार्चितपदद्वयां मातरं सर्वजन्तूनां भजे नित्यं हरिप्रियां मत्यच्च सिद्धिदां रम्यामाद्यां चन्द्रसहोदरीं दयाशीलां महामायां भजे नित्यं हरिप्रियाम् इन्दिरामिन्द्रपूज्यां च शरच्चन्द्रसमाननां मन्त्ररूपां महेशानीं भजे नित्यं हरिप्रियां क्षीराब्धितनयां पुण्यां स्वप्रकाशस्वरूपिणीं इन्दीवरसानां शुद्धां भजे नित्यं हरिप्रियां सर्वतीर्थस्थितां धात्री भवबन्धविमोचनीं नित्यानन्दां महाविद्यां भजे नित्यं हरिप्रियां स्वर्णवर्णसुवस्त्रां च रत्नग्रैवेयभूषणां ध्यानयोगादिगम्यां च भजे नित्यं हरिप्रियां सामगानप्रियां श्रेष्ठां सूर्यचन्द्रसुलोचनां नारायणीं श्रियं पद्मां भजे नित्यं हरिप्रियां वैकुण्ठे राजमानां च सर्वशास्त्रविचक्षणां निर्गुणां निर्मलां नित्यां भजे नित्यं हरिप्रियां धनदां भक्तचित्तस्य सर्वकाम्यप्रदायिनीं बिन्दुनादकलातीतां भजे नित्यं हरिप्रियां शान्तरूपां विशालाक्षीं सर्वदेव नमस्कृतां सर्वास्ताविनिर्मुक्तां भजे नित्यं हरिप्रियां स्तोत्रमेतत् प्रभाते यः पठेत् भक्त्या युतो नरः सदनं कीर्तिमाप्नोति विष्णुभक्तिं च विन्दति।